गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अत्र सृष्टेः पूर्वम् एक एव आत्मा आसीत्। आत्मा एक एव आसीत् इत्यस्य तात्पर्यं किं भवति? स एव निमित्तकारणं तदेव स एव निमित्तकारणं स एव उपादानकारणमपि भवति। यदि उपादानकारणमपि स एव भवति तदा अनन्तरकाले यद्यदुत्पद्यते तत्सर्वं स एव भवति इत्यर्थः। तस्मात् भिन्नः न किञ्चित् भवति इत्यर्थः। अत्र पश्य अत्र पश्य केचन द्वैतिनम् अब्रह्ममतानां कार्यकारणभावः विचारितः ह्यः। अद्य द्वैतिनां विचारं कुर्मः। द्वैतिनः मन्यन्ते जीवजगदपि ईश्वरेण न सृष्टौ। जगदपि अस्ति सत्यमिति वदन्ति खलु। जगदपि सत्यं जीवोऽपि सत्यम्। ईश्वरात् पृथक्तापि सत्या। जीवः सत्यं जगत् सत्यं तेषाम् अस्तित्वं सत्यं भवति पूर्वमेव। तर्हि ईश्वरः किं सृजति? ईश्वरस्य सृष्टेः तात्पर्यं किं? सृष्टेः प्रयोजनं किम्? अव्यक्तं व्यक्तं करोति तावदेव। अव्यक्तं व्यक्तं करोति इत्युक्ते अन्यत्र स्थितम् अन्यत्र आनयति, अथवा आवृतम् अनावृतं करोति तावदेव। आवृतम् अनावृतं करोति, एकत्र स्थितम् अन्यत्र आनयति। अन्यत्र ईश्वरस्य कार्यं ट्रान्स्पोर्ट् मात्रमेव, न तु सृष्टिः। एवं किल? द्वैतिनां पक्षे ईश्वरस्य सृष्टेः प्रयोजनं किम्? पूर्वम् अविद्यमानस्य नूतनतया आविर्भावः सृष्टिरुच्यते। ईश्वरः परमात्मा एक एव आसीत्, नान्यत् किञ्चन मिषत्। अन्यत् किमपि नासीत्। तदा अन्यत् सृजति इत्युक्ते आत्मतः एव अन्यत् सृजति इति वक्तुं शक्यते। यदि स्रष्टव्यम् अन्यत् पूर्वमेव अस्ति चेत् ईश्वरः किं करोति? ईश्वरस्य कार्यं किं? ते असकृत् मन्यन्ते, असकृत् वदन्ति। तत्र उच्यते ईश्वरः सत्यसङ्कल्पः। ईश्वरः सङ्कल्पपूर्वकं सृजति। ईश्वरः सङ्कल्पपूर्वकं सृजति, तस्य सङ्कल्पः सत्यः, अत एव जगत् सत्यम्। एवं किल ते वदन्ति? जगत् सत्यमिति। जगत् सत्यमित्युक्ते को अर्थः? अस्ति इत्यर्थः। जगत् सत्यं कुतः? कारणं किम्? ईश्वरेण सृष्टत्वात् सत्यम् इति वदन्ति। ईश्वरेण सृष्टत्वात् सत्यम् इति। यत् पूर्वं नासीत् अनन्तरं सृष्टं तत् सत्यम् इति वदन्ति। अत्र ब्रूहि पूर्वमेव विद्यमानश्चेत् ईश्वरः सतत्वं सृजति। डस् ही क्रिएट इट्स एक्सिस्टेंस? जगतः जीवानां च जगतः जीवानां च अस्तित्वम् अथवा सतत्वं सृजति। सतत्वं न स्रष्टुमर्हति तेषां पक्षे। कुतः? सतत्वं पूर्वमेव अस्ति। तर्हि किं सृजति? तेषां व्यापारमेव सृजति तावदेव। तेषां व्यापारं यो निर्व्यापारः जीवजगत् निर्व्यापारः व्यापारयोग्यो भवति तावदेव सृजति। अयं प्रश्नः अस्मज्जनैः अद्वैतिभिः कदाचित् कृतः किम्? अहं न स्मरामि तेषां परस्परचर्चा। द्वैताद्वैतिनोर्मध्ये ये चर्चाः आसन्
चर्चासु तर्कं विहाय तार्किकभाषां विहाय मुख्य अंशः सिद्धान्तपर अंशः वेदांत विषयाः वेदांत अभिप्रायाः कथं तैः विचारितं तेषाम् आक्षेपः कः अस्मज्जनानां प्रतिवचनं किम् अस्मज्जनानाम् आक्षेपः तेषां प्रतिवचनम् एतत् चरित्र इतिहासः लेखनीयः चर्चायाः इतिहासः तार्किकभाषां विहाय तेन किं भवति चर्चायां के विषयाः का युक्तयः आनीताः युक्तीनां परिहारः अस्मज्जनैः कथं कृतम् अथवा अस्मज्जनैः आनीतः उत्थापिताः युक्तयः कथं तैः समाधत्ताः कथं तैः परिहृताः इति एतेषाम् इतिहासः लेखनीयः तदा सामान्यजनानां विवेकाय उपयुज्यते विवेकार्थं विचारार्थम् उपयुज्यते वेदान्तस्य प्रयोजनं विवेकः विचारः आत्मानुभवस्य विचारः अन्वेषणं न तु तर्कभाषायां व्यर्थीकरणं कालस्य व्यर्थत्वापादनं तर्कभाषायाम् एवं किल अत एव ते मन्यन्ते ईश्वरः सृष्टिकर्ता इति उपनिषद् ब्रूते उपनिषदन्यच्च ब्रूते स सत्यसङ्कल्पः इति सत्यसङ्कल्पेन ईश्वरेण सृष्टं जगत् जीवो वा कथम् असत्यं भवतः इति तेषाम् आक्षेपः अतः श्रुतिप्रामाण्यात् वयं जीवाश्च जगच्च सत्यं मन्यामहे इति अस्माकं सिद्धान्तः इति ते निश्चिन्वन्ति अस्तु अत्र जगत्तु सत्यं मन्यन्ते भवन्तः सत्यमित्युक्ते पूर्वमेव अस्ति अथवा अनन्तरं सृज्यते पूर्वं नासीत् अनन्तरं सृज्यते अविद्यमानं सृजते इत्युक्ते अविद्यमानं शून्यात् सृजते इत्यायाति अविद्यमानं सृजते इत्युक्ते शून्यात् सृजते इत्यायाति देन् शून्यात् सृजते इत्युक्ते यो आक्षेपः बौद्धेषु कृतः बौद्धानाम् अनुयायित्वेन अद्वैतिषु आक्षेपः कृतः बौद्धानाम् अनुयायित्वम् आरोप्य बौद्धानाम् अनुयायित्वं वेदान्तिषु आरोप्य तेषां निन्दा कृता आक्षेपः कृतः कथं शून्यात् जगज्जायते एते शून्यवादिनः मायावादिनः इति अद्वैतिनो निन्दिताः तर्हि कथं जायते सृष्टेः पूर्वं प्रकृतिरासीदित्युक्ते सृष्टेः पूर्वं जीवाश्च जगच्च पूर्वमेव आसीदित्युक्ते तर्हि ईश्वरस्य सृष्टौ किं तात्पर्यम् अस्तित्वं पूर्वमेव अस्ति किं सृजति ईश्वरः अस्तित्वम् एकस्मात् स्थानात् स्थानान्तरं प्रापयति तावदेव स्थानान्तरे विद्यमानस्य स्थानान्तरं प्रापयति अथवा रूपान्तरे विद्यमानस्य रूपान्तरं प्रापयति तावदेव खलु रूपान्तरे विद्यमानस्य रूपान्तरं प्रापयति स्थानान्तरे विद्यमानस्य स्थानान्तरं प्रापयति वयमपि तदेव वदामः नामरूपसृष्टिः अव्यक्तं व्यक्तमाप्नोति अव्यक्तमिति नामरूपरहितं तद् रूपरहितं रूपं धारयति रूपरहितं रूपं धत्ते किञ्चित् प्रातीतिकभेदः वयं वदामः सतत्वभेदो नास्ति सतत्वं तु अस्तित्वं पूर्वमेव अस्ति अस्तित्वं स्रष्टुं न शक्यते अस्तित्वं सृज्यते चेत् को दोषः शून्यात् उत्पत्तिर्भवति अविद्यमानं सृज्यते चेत् शून्यात् उत्पत्तिर्स्यात् विद्यमानमेव सृज्यते चेत् विद्यमानस्य सृष्टिः कथं भवति केवल प्रातीतिकसृष्टिर्भवति
रूपान्तर रूपभेदः एव सृष्टिर्भवति। रूपभेदः, देशभेदः, कालभेदः अथवा व्यापारभेदः तावदेव, किन्तु वस्तुतः सृष्टिर्न भवति, एवं वक्तव्यं भवति। तेषां सिद्धान्तं विस्तरेण अहं न जानामि इति अत्रैव विरमामि, अत्रैव विसृजामि ಅಂದರೆ ಲೀವ್ ಇಟ್ ಎಟ್ ದಿಸ್, विसृजामि, न तु अग्रे इतोपि विचारयितुं तेषां पक्षस्य ज्ञानं मे नास्ति। तेषां पक्षम् इतोपि विस्तरेण अहं न जानामि। तेषां ग्रन्थः पठितव्यः, किन्तु अत्र ग्रन्थोपि नास्ति। सर्वेपि ग्रन्थाः तत्रैव होळिनरसीपुरे सन्ति। एतदर्थमेव कालो गच्छति। सन्देहे सति पाठानन्तरं पुनः ग्रन्थं गृहीत्वा पठामि। अस्मिन् विषये तेषां पक्षः कः इति, तेन कञ्चित् कालम् अस्मिन् गच्छति। एवं यावद्दिनं किं कुरुते इत्युक्ते कालम् एवमेव गच्छति। किन्तु अयं तु अतिमुख्यविषयः। एतदर्थमेव सन्यासिनां जीवनमस्ति, तत्त्वचिन्तनाय। अन्येषां समयः न्यूनः। ते स्वकीयधर्मे, गृहस्थधर्मे वा अन्यधर्मे व्यापृताः सन्ति इति तेषां ते किमुच्यते, कालाभावः उच्यते, कालसङ्कोचः तेषाम्। अभावः सङ्कोचः, अभावः इत्युक्ते नास्ति, सङ्कोचः इत्युक्ते लिमिटेड। कालसङ्कोचः इत्युक्ते कालाभावः, दट वी आर इज ए लिटरल ट्रांसलेशन। आई हैव नो टाइम ಅಂದರೆ ದಟ್ಸ್ ಎ ಲಿಟರಲ್ ಟ್ರಾನ್ಸ್ಲೇಷನ್ ಆಫ್ ಇಂಗ್ಲಿಷ್ ಭಾಷಾ, न तु कालाभावः इति न। कालाभावः इत्युक्ते कालस्य न्यूनता, अल्पत्वम्। अल्पकालः इत्युक्ते कालसङ्कोचः। सन्यासिनाम् अत एव न केवलं सन्यासिनः, ब्राह्मणानामपि अयं धर्मः। स्वकीयं नित्यकर्माणि अनुष्ठाय अवशिष्टसमये शास्त्रविचारे एव कालं यापयेयुः। तदर्थमेव तेषां धर्मः स्वधर्मं परित्यज्य अन्यधर्मं नाचरेत्। अत एव दक्षिणाग्रहणे तेषाम् अधिकारः। दक्षिणां गृहीत्वैव जीवेयुः। कुतः? ते इंटलेक्चुअल्स् बौद्धिकजीविनः स्वकीयजीवननिर्वाहाय जीविकार्थं भिक्षां गृह्णीयुः इति शास्त्रस्य विधानं शास्त्रं विददाति। अन्येषां धर्मो भवति तेभ्यः किञ्चित् यथेष्टं यथाशक्ति किमपि वस्त्रादिकं भोजनादिकं दद्युः। तेन स्वकीयकालम् अस्मिन् वेदान्तचर्चायां यापयित्वा सूक्ष्मतया विचार्य च तत् उत्तमविषयान् आनीय सर्वेभ्यः उपदिशन्ति। तत्तत् ग्रहणसामर्थ्यानुगुण्येन। सर्वेभ्यः इत्युक्ते सर्वेभ्यः सर्वोपि वेदान्तः उपदिश्यते इति नार्थः, किन्तु तत्तत् ग्रहणसामर्थ्यं तस्य आवश्यकतानुगुण्येन, तत्तत् आवश्यकतानुगुण्येन ग्रहणसामर्थ्यानुगुण्येन यावदपेक्षितं तावन्मात्रं ज्ञानं तस्मै दीयते। शूद्राणां ज्ञानं न देयम् इति नार्थः। यद्यपि मनुस्मृतौ शूद्राणां ज्ञानं न देयम् इत्युक्तं, तत्र तु शूद्राणां ज्ञानं न देयमित्युक्ते मनुस्मृतिः वेदयज्ञयागादयः ते नानुतिष्ठन्ति। यज्ञानां सूक्ष्मार्थग्रहणे किं प्रयोजनं तेषां? वृथा कालयापनं भवति, वृथा च चर्चा भवति, बुद्धिनाशो भवति। अस्मत् धर्मेण असम्बद्धस्य चर्चायां किं प्रयोजनं भवति? यज्ञयागादीनां सूक्ष्मतया अध्ययनेन तेषां किमपि प्रयोजनं भवति किम्? किन्तु जीविकार्थं या वृत्तिरस्ति, जीवनवृत्तिः, तस्मिन् वृत्तौ एव ते समयं यापयेयुः, वृत्तिज्ञानं प्राप्नुयुः, वृत्तिज्ञानं प्राप्य च वृत्तिम् आचरेयुः। यज्जीवनार्थम् अपेक्षितं किञ्चित् रोगे सति औषधज्ञानं, सामान्यज्ञानं, आरोग्यसूत्राणां ज्ञानं, किञ्चित् धर्मज्ञानं, एतत् यद्यदपेक्षितं तत् अवश्यं शिक्षेरन्।
तत्र निषेधो नास्ति। अत एव शूद्राणां सामान्यनिषेधः न तु सामान्यज्ञाननिषेधः। मनुस्मृतौ यो ज्ञाननिषेधः शूद्राणाम् उपदेशनिषेधः उक्तः स तु सामान्यनिषेधः न तु विशेषनिषेधः। विशेषनिषेधः सामान्यनिषेधः अनयोर्भेदं जानासि। सामान्यनिषेधः इत्युक्ते इन् जनरल् एनी नालेज् आल् नालेज् निषेधः। सामान्यशब्दस्य अस्मत् संस्कृतभाषायाम् अस्मत् शास्त्रीयभाषायाम् अर्थः अन्यः। सामान्यनिषेधः इत्युक्ते ब्लाङ्केटिङ्ग् ज्ञानस्य निषेधः। इत्युक्ते सर्वज्ञानं येषु दिनेषु सर्वज्ञानं सर्वेपि इच्छन्ति। सर्वज्ञानं प्राप्य किं कुर्वन्ति? समयः वृथा भवति। कश्चन सैन्स् विद्यां पठन्ति, अनन्तरकाले सः बेङ्क् मध्ये उद्योगं करोति। किं प्रयोजनं तस्य? अथवा कामर्स् पठित्वा किमपि अन्यत् कार्यं करोति। तस्य ज्ञानस्य किं प्रयोजनं? वृथा भवति न वा? एतादृशज्ञानम् अनपेक्षितमिति। स्ववृत्त्यै सजीविकार्थं सजीवनवृत्तेः निर्वहणाय यावद् ज्ञानम् अपेक्षितं तदवश्यं पठनीयं। सामान्यज्ञाननिषेधः इत्युक्ते तस्य वृत्तेरसम्बद्धज्ञानस्य सर्वेषां ज्ञानानां निषेधः। अन्यज्ञानानाम् अध्ययने किं भवति? समयो वृथा गच्छति, कालः वृथा गच्छति। बुद्धौ अनपेक्षितविषयाणां पूरणेन बुद्धौ संस्कारः आयाति। तान् विषयानेव बुद्धिः पुनः पुनः तत्रैव गच्छति। तान् विषयान् चिन्तने रतो भवति, स्वधर्मं परित्यजति। शूद्रस्य क्षत्रियाणामपि यावदपेक्षितं तावत् शिक्षणीयं। वैश्यानामपि यावदपेक्षितं तावत् शिक्षणीयं। ब्राह्मणस्यापि सामान्यज्ञानं सर्वेषां समानं, किन्तु तत्तत् विशिष्टधर्मस्य ज्ञानं तु तत्तत् वर्णानाम् एव ज्ञानं भवेत्। उदाहरणार्थम् अस्मत् वर्णव्यवस्थायां यादृशमस्ति तस्मात् अथवा ततः व्यवस्थातः आधुनिकव्यवस्थया शिक्षणीयः अंशः कश्चन अस्ति। क इति चेत् दशमकक्षापर्यन्तं, दशमवर्ग वा कक्षा वा, दशमकक्षापर्यन्तं सर्वेभ्यः समानविद्या दीयते। तत्रापि समानविद्या इत्युक्ते आरोग्यसूत्रं, नीतिशास्त्रं, व्यवहारनीतिः तत्र नास्त्येव। व्यवहारनीतेर्ज्ञानमस्ति किं? व्यवहारनीतेर्ज्ञानं नास्ति। एन्वैरन्मेण्ट्, पर्यावरणज्ञानं न दीयते, किन्तु तत्रापि सैन्स् इत्यादि ज्ञानं दीयते। तत्सर्वं व्यर्थं। दशमकक्षानन्तरं तस्य वृत्तिः निश्चेतव्या। अग्रे गत्वा कां वृत्तिम् आहरिष्यति, अवलम्बिष्यते, कां वृत्तिम् अवलम्बिष्यते इति निश्चेतव्या। सो तद्वृत्त्यनुगुण्येन तस्य शिक्षा दातव्या। एवं किल? तदा किं भवति? तस्य असम्बद्धज्ञानार्जने व्यर्थं न भवति। कालादिकानां व्यर्थता न स्यात्। दशमकक्षानन्तरं कां वृत्तिम् अवलम्बते? अधुना विद्यां सर्वं समाप्य वृत्तिम् अन्विष्यति। आदौ वृत्तिं निश्चित्य विद्याम् उपदिशेत्। कासुचित् वृत्तिषु एवं भवति। आल्रेडी ही सेलेक्टेड एंड ट्रेनिंग इज गिवन। कासुचन वृत्तिषु एवमस्ति, अधुनापि अस्ति। ही सेलेक्टेड, अनन्तरं विद्या दीयते। आगुत्तदल्लवे केलवु प्रोफेशनल कोर्सेस् की येषु दिनेषु एवं भवति, तथैव भवेत्। अयं प्राचीनव्यवस्थायाम् एवमासीत्। अत एव सर्वेषां विद्या अनपेक्षिता। तत्तत् विद्या सामान्यविद्या सर्वैः प्राप्तव्या,
विशेषविद्या तत्तत् वृत्तिजनेषु स्वकीय सीनियर् वृत्तौ स्थिताः अस्मज्ज्येष्ठेभ्यः शिक्षेता इति। अत एव एतत् विद्या वेदविद्या तेषाम् अनपेक्षिता इति यो निषेधः अस्ति, शूद्राणां यो निषेधः अस्ति स वेदविद्याविषयकनिषेधः, न तु शूद्रविद्यानिषेधो नास्ति, ब्राह्मणविद्यानिषेधः। एतत् अनवगम्य अथवा जानन्तोपि किमुच्यते बुद्धिपूर्वकं निन्दां कर्तुम् इच्छन्ति, बुद्धिपूर्वकम् आरोप्य निन्दां कर्तुम् इच्छन्ति। ब्राह्मणविद्यया शिक्षणेन तस्य किं स्यात्, किं प्रयोजनं स्यात्, किं स्यात् इत्युक्ते किं स्यात् प्रयोजनं तस्य? कालवृथा। न केवलं तत् स्वकीयवृत्तेः शिक्षणाय समयः न भविष्यति। तथा अस्तु नाम अत्र अतएव स्वस्वधर्मः ब्राह्मणानामयं धर्मः तत्त्वचिन्तने अथवा शास्त्रचिन्तने कालं यापयेयुः। अतएव अवशिष्टसमये स्वधर्मं नित्यकर्माणि आचर्य शेषकाले निरन्तरं शास्त्रचिन्तने रताः भवेयुः। तत्र अतएव पश्य, अयं तु किञ्चित् अनुप्रसक्तविषयः आगतः, तद्विहाय पुनः प्रसक्तं विषयं पठामः। अनुप्रसक्तं त्यक्त्वा समाप्य प्रसक्तविषयं पठामः। एवं किल? अस्तु, तर्हि ईश्वरः किं सृजति? पूर्वमेव अस्ति चेत् सृष्टौ किं तात्पर्यं? पूर्वमेव विद्यमानस्य कथं सृजति? तस्य स्थानान्तरे विद्यमानस्य स्थानान्तरप्राप्तिः, रूपान्तरे विद्यमानस्य रूपान्तरप्राप्तिः, तदेव अस्माभिरुच्यते। नामरूपसृष्टिरेव, रूपान्तरप्रापणमेव सृष्टिर्नाम। वेदान्तिभिः अद्वैतिरपि रुच्यते रूपान्तरप्राप्तिरेव, सत्तायां सृष्टिर्नास्ति, सत्तायां सृष्टिर्नास्ति, रूपान्तरप्रापणमेव सृष्टिः। अद्वैतिरपि स एव उच्यते। एवं किल? ते वृथा आग्रहवशात् अन्यपक्षं श्रोतुमेव नेच्छन्ति, श्रुत्वापि यथावत् ग्रहीतुं नेच्छन्ति। अद्वैतिनां पक्षं यथावत् अगृहीत्वा वृथैव वादं कुर्वन्ति इति भाति। अतएव जिज्ञासुना चर्चा कर्तव्या। जिज्ञासुभिरेव परस्पर चर्चा, वादः इत्युक्ते चर्चा। जिज्ञासुभिरेव वादः कर्तव्यः, न तु जिगीषुभिः। जिगीषुणा वादे कृते न किञ्चित् शिक्षते। प्रत्युत साग्रहं स्वकीयपक्षमेव समर्थयति। साग्रहसमर्थने शिक्षणं न भवति, नूतनस्य आविष्करणं न भवति। यथा कथञ्चित् येन केनापि तर्केण मदीयपक्षः एव समर्थयितव्यः इति साग्रहं चर्चां करोति। साग्रहवादे यथा कथञ्चित् दोषे सत्यपि ममैव पक्षः समर्थनीयः इति। तेन किं स्यात्? प्रयोजनं किं स्यात्? दोषाः स्वकीयपक्षे वा स्युः, अन्यस्य पक्षे वा। यत्र कुत्रापि दोषः अस्ति तं दोषम् अवगच्छेत्, अङ्गीकुर्यात्। दोषः अस्ति चेत् अस्मत् पक्षे वा अन्यस्मिन् पक्षे वा विद्यमानदोषम् अङ्गीकुर्यात्, विद्यमानगुणमपि अङ्गीकुर्यात्। यत्र गुणः अस्ति स्वपक्षे वा परपक्षे वा, यत्र गुणः स अङ्गीकार्यः, तदैव ज्ञानं वर्धते। नो चेत् ज्ञानापेक्षया आग्रहः द्वेषः वर्धते। ज्ञानं न वर्धते, विवेकज्ञानं न वर्धते, आग्रहः वर्धते, द्वेषः वर्धते। एवं किल? अतएव वादः जिज्ञासुना वादः कार्यः। जिज्ञासु इत्युक्ते गुणदोषविवेकार्थं कार्यं। गुणः यत्रापि भवेत् अङ्गीकार्यः, दोषः यत्रापि भवेत् मत्पक्षे वा परपक्षे वा
स्वपक्षे वा परपक्षे वा यत्र कुत्रापि गुणदोषौ स्तः ते गुणदोषाः अवश्यम् अङ्गीकर्तव्यं करणीयौ अस्तु। आत्मैव आसीत्, अत्र पूर्वम् आत्मा एक एव आसीत् इति वदति। अन्यत् पक्षः ते वदन्ति जीवजगत् प्रकृतिपूर्वमेव अस्ति इति मन्यन्ते। अद्वैतेतरे जनाः, अद्वैतेतरे सिद्धान्ते वादिनः, अद्वैतेतरवादिनः मन्यन्ते प्रकृतिः ईश्वरात् पृथक् प्रकृतिः अस्त्येव। ईश्वरात् पृथक् प्रकृतिपूर्वमेव अस्ति, आत्मा एकः एव अस्ति इति वक्तुं न शक्यते। अयमपि मुख्यविषयः। पश्य, उपनिषदनुगुण्येन वयं मन्यामहे ईश्वरः एक एव अस्ति, अद्वितीयं ब्रह्म एक एव अस्ति। ते मन्यन्ते ईश्वरोऽपि अस्ति, प्रकृतिरपि अस्ति। लक्ष्मी प्रकृति इत्यादिकं यद् ब्रुवन्ति ते, प्रकृतिरपि अस्ति। प्रकृतिरपि अस्ति चेत् उपनिषद्वाक्यम् ईश्वरः एक एव अस्ति, तदन्यत् सर्वं यदपि क्रियते यदपि सृज्यते तदनन्तरमेव सृज्यते इति उपनिषत् साक्षात् वदति। अनेन उपनिषद्वाक्येन तेषां पक्षः विरुणद्धि। तेषां पक्षे किं भवति? ईश्वरात् भिन्नं प्रकृतिरस्त्येव। ईश्वरात् भिन्नं प्रकृतिरस्ति चेत् प्रकृतिं किञ्चित् परिवर्तयति जगद्रूपेण जीवरूपेण च। प्रकृतिं जगद्रूपेण देहादिरूपेण परिवर्तयति तेषां पक्षे। तेषां पक्षे ईश्वरात् भिन्नं प्रकृतिरस्ति, प्रकृतिं न सृजति, प्रकृतिं किमपि परिवर्तयति, तावदेव। अत्र तु उच्यते ईश्वर एक एव अस्ति। ईश्वर एक एव अस्ति इत्युक्ते प्रकृतिरपि अध्यस्था इति अङ्गीक्रियते अस्माभिः। प्रकृतिरपि अध्यस्था। ते मन्यन्ते ईश्वरादपि अन्यदस्ति चेत् ईश्वरः किं सृजति? ईश्वरात् अन्यं सृजति किम्? अत्र तु ईश्वरः आत्मनो अन्यत् सृजति। अद्वैतिनां पक्षे ईश्वरः एक एव अस्ति चेत् ईश्वरात् अन्यद् यद्यद् भाति तत्सर्वम् ईश्वरे कल्पितमेव। कल्पितं द्विविधं, स्वाभाविकतया कल्पितं तदेव अध्यस्तमुच्यते अद्वैतिभिः। अद्वैतिभिः यत् स्वाभाविक अध्यासः प्रकृतेरध्यासः उच्यते, अध्यास इत्युक्ते कल्पना। कल्पना इत्युक्ते ईश्वरस्वरूपे नास्ति तथापि तत्र कल्पिततया भाति इत्यर्थः। यद्यपि प्रकृतिं मायां स्वाभाविकम् अनादिं मन्यामहे, अनादिरपि ईश्वरे कल्पिता एव। कल्पिता इत्युक्ते अवान्तर कल्पिता इति नार्थः। स्वाभाविका, स्वभावेनैव कल्पिता, अनादित्वेन कल्पिता, न तु कालान्तरे कल्पिता इति नार्थः। स्वाभाविका। मायादिकम् अध्यास इत्युक्ते स्वाभाविकं। माया अथवा प्रकृति स्वाभाविकतया ब्रह्मणि कल्पिता, प्रकृतितः जगत् अवान्तरतया कल्पिता। अत्र भेदं पश्य। प्रकृति स्वाभाविकतया कल्पितं, प्रकृतितः जगत् अवान्तरेण कल्पितम्। अवान्तरमित्युक्ते किमुच्यते? ಅದಕ್ಕೇನೋ ಶಬ್ದ ಇದೆ, ಕಶ್ಚನ ಶಬ್ದ ಅಸ್ತಿ. ಅವಾಂತರನ ಸನಿಮಿತ್ತಂ ಪದಂ ಸ್ಮೃತಿಂ ನಾಯಾತಿ ಸಮಯೋಹಿ. ಪರೋಕ್ಷ ಅಲ್ಲಪ್ಪ, ಇನ್ಸಿಡೆಂಟಲ್ಗೆ ಏನು ಹೇಳ್ತಾರೆ? ನ್ಯಾಚುರಲ್ ಇನ್ಸಿಡೆಂಟಲ್ ಏನೋ ಇದೆ ಶಬ್ದ, ಅಧುನಾ ನಾಯಾತಿ. ಅಸ್ತು ನಾವು ಅತಯೇವ
ಸಾರ್ ನೋ, ಅದು ಇಲ್ಲೇ ಇದೆ, ಮನಸ್ಸಿನಲ್ಲಿದೆ, ಇಲ್ಲೇ ಬರ್ತಾನೆ ಇಲ್ಲ ಅದು. ಅಸ್ತು ತೇ ಆನುಷಂಗಿಕಂ ಸತ್ಯಂ. नो आनुषंगिकं समीपम् आगतं तत्रापि किञ्चित् कश्चन भेदः अस्ति, कश्चन भेदः अस्ति. अस्तु, आनुषंगिकमेव स्वाभाविकम्. आनुषंगिकम् इत्युक्ते अनुसंगः इत्युक्ते तत् कनेक्टेड् ಎಂದಾಗುತ್ತದೆ. ಸಂಘ ಇತ್ಯುಕ್ತೆ ಕನೆಕ್ಟೆಡ್. ಆನುಷಂಗಿಕಂ ಅಂದರೆ ಅನುಸಂಗಃ ಅಂದರೆ ಅನುಸೃಜ್ಯ ಅನುಸಕ್ತಃ ಇತ್ಯುಕ್ತೆ ಇತಿ ಒಂದು ಬಂದರೆ ಅದರ ಜೊತೆಗೆ ಬರುವುದು ಅಂತ ಅರ್ಥ. ಜೊತೆಗೆ ಬರುವುದಕ್ಕೆ ಆನುಷಂಗಿಕ ಹೇಳ್ತೀವಿ. ಅತಯವ ಆನುಷಂಗಿಕ ಪೂರ್ತಿ ಆನುಷಂಗಿಕ ಅಲ್ಲ. ಒನ್ ಈಸ್ ನ್ಯಾಚುರಲ್, ಅನದರ್ ಈಸ್ ಇನ್ಸಿಡೆಂಟಲ್ ಇಂಗ್ಲೀಷ್ನಲ್ಲಿ ಹೇಳ್ತೀವಿ ನಾವು. ಅಸ್ತು, ಅದು ಮತ್ತೆ ಬಂದಾಗ ಹೇಳ್ತೀವಿ. ನನ್ನ ಪುಸ್ತಕ ಎಲ್ಲೋ ಇಟ್ಟೆ ಅದು. ಸೊ ಅತ್ರ ಪಶ್ಚಾತ್ ತೋ ಈಶ್ವರಃ ಸೃಜತಿ ಚೇತ್ ಕಿಂ ಸೃಜತಿ ಪ್ರಕೃತಿ ಪೂರ್ವಮೇವ ಅಸ್ತಿ ಚೇತ್ ಅತ್ರ ಉಪನಿಷದ್ ವಾಕ್ಯಾತ್ ವಿರೋಧೋ ಭವತಿ ತೇಷಾಂ ಪಕ್ಷಃ. ಬ್ರಹ್ಮ ಏಕ ಏವ ಅಸ್ತಿ ಆತ್ಮ ಏಕ ಏವ ಇತಿ ತೇ ಮನ್ಯಂತೆ ಆತ್ಮಾಪಿ ಅಸ್ತಿ ಪ್ರಕೃತಿರಪಿ ಅಸ್ತಿ ಈಶ್ವರಃ ಪ್ರಕೃತಿಂ ಗೃಹೀತ್ವಾ ಜಗತ್ ಸೃಜತಿ ಇತಿ. ಅಂದರೆ ಆತ್ಮತಃ ಭಿನ್ನ ವಿದ್ಯಮಾನಾಂ ಪ್ರಕೃತಿಂ ಆದಾಯ ಸೃಜತಿ. ಆತ್ಮತಃ ಭಿನ್ನ ಪೂರ್ವಮೇವ ಅಸ್ತಿ. ಉಪನಿಷದ್ ವಾಕ್ಯಾತ್ ವಿರೋಧೋ ಜಾಯತೆ. ಅತಯವ ते किं कुर्वन्ति कथञ्चित् तत् परिवर्त्य किमुच्यते श्रुतहानिम् अश्रुतकल्पनां कुर्वन्तः सृजन्ति. श्रुतहानिम् अश्रुतकल्पनाम् इत्युक्ते तत्र आत्म एक एव अस्ति इत्युक्ते स्वतन्त्रम् एक एव अस्ति, परतन्त्रं बहवो भवेयुः. अत्र उपनिषत्तु स्वतन्त्रः एक एव अस्ति, परतन्त्रास्तु आत्मनः पृथक् भवन्ति इति उक्तं किम्? ಇಲ್ಲಿ ಉಪನಿಷತ್ತಿನಲ್ಲಿ ಆತ್ಮ ಒಂದೇ ಇದೆ, ಬೇರೆ ಇಲ್ಲ ಅಂದರೆ ಸ್ವತಂತ್ರವು ಒಂದೇ ಇದೆ, ಪರತಂತ್ರ ಇರಬಹುದು. ಪರತಂತ್ರ ಇರುವುದು ಲೆಕ್ಕಕ್ಕೆ ಬರಲ್ಲ. ಸ್ವತಂತ್ರವು ಒಂದೇ ಇದೆ, ಪರತಂತ್ರವು ಹೆಚ್ಚಿರಬಹುದು. ಅದರಿಂದ ಒಂದೇ ಇದೆ ಅಂದರೆ ಸ್ವತಂತ್ರ ಒಂದೇ ಇದೆ ಎಂದು ಸ್ವತಂತ್ರ ಇತಿ ವಿಶೇಷಣಂ ಯೋಜಯಿತ್ವ ಅಸ್ಯ ವಾಕ್ಯಸ್ಯ ಅರ್ಥಂ ಕುರುವಂತಿದೆ. ಏವಂ ಕಿಲ. ಇದು ನಾನು ನೋಡಲಿಲ್ಲ, ಇದು ಅಹಂ ಕಲ್ಪಯಾಮಿ. ಏವಂ ಅವರು ಮಾಡುತ್ತಿರಬಹುದು ಎಂದು. ಅಲ್ಲವೇ? ಹಾಗೆ ಮಾಡುತ್ತಿರಬಹುದು. ಆತ್ಮ ಏಕ ಏವ ಅಸ್ತಿ ಇತ್ಯುಕ್ತೆ ಸ್ವತಂತ್ರ ಆತ್ಮ ಏಕ ಏವ ಅಸ್ತಿ, ಪರತಂತ್ರ ಆತ್ಮ ಬಹವಃ ಸಂತಿ, ಆತ್ಮನ ಸಹ ಅನೇಕೆ ಸಂತಿ. ಅತಯೇವ ಏಕ ಏವ ಅಸ್ತಿ ಇತ್ಯುಕ್ತೆ ಸ್ವತಂತ್ರಃ ಏಕ ಏವ ಅಸ್ತಿ, ಪರತಂತ್ರೋಪಿ ಅಸ್ತಿ ಇತಿ. ಪರತಂತ್ರೋಪಿ ಅಸ್ತಿ ಚೇತ್ ಏಕತ್ವಂ ಕಥಂ? ವಯಂ ಮನ್ಯಾಮಹೇ ಸರ್ವಮಪಿ ಏಕಮೇವ ಅಸ್ತಿ. ಸ್ವತಂತ್ರ ಪರತಂತ್ರ ಭೇದ ಕಾರಣಂ ಅನಪೇಕ್ಷಿತಂ. ಸ್ವತಂತ್ರ ಪರತಂತ್ರ ಭೇದಂ ವಿನಾ ಸರ್ವಮಪಿ ಏಕರೂಪಮೇವ ಅಸ್ತಿ ಇತಿ ಸಾಕ್ಷಾತ್ ಉಪನಿಷದಃ ಅರ್ಥಃ. ते किञ्चित् विकृत्य अर्थं कुर्वन्ति, अश्रुतकल्पनां कुर्वन्ति. उपनिषद् वाक्यं तु साक्षात् स्वतन्त्रं परतन्त्रमिति विशेषणं न ददाति. विशेषणं ददाति किम्? अत्र न चेत् ऐतरेय उपनिषदि न चेत् अन्यत्र बृहदारण्यके वा मुण्डके वा कुत्रचिदपि स्वतन्त्रं ब्रह्मास्ति, परतन्त्रमपि किञ्चिदस्ति. अत एव सृष्टेः पूर्वं द्वैतमस्ति इति कुत्रचिदुक्तं किम्? सृष्टेः पूर्वं एकम् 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 इति सर्वाः उपनिषदः समानतया एतद् वदन्ति. एकमेव अस्ति, स्वतन्त्र परतन्त्र इति विशेषणं न ददति. विशेषणं विना स्वतन्त्र परतन्त्र इति विभागम् अकृत्वा स्वतन्त्र परतन्त्र विभागरहितम् एक एव इति वदन्ति. ಅಷ್ಟು ಸಮಯವೂ ಅತೀತಃ. ನನ್ನ ವಿಚಾರ ನಿಧಾನವಾಗಿ ನಡೆಯುತ್ತದೆ. ಅದೊಂದೇ ನನ್ನದು ದೊಡ್ಡ ವೀಕ್ನೆಸ್ಸು, ನಿಧಾನವಾಗಿ ವಿಚಾರ. ಅದಕ್ಕೋಸ್ಕರ ಇಷ್ಟೆಲ್ಲ ತುಂಬ ಟೈಮ್ ತೊಗೊಳ್ತೀನಿ ಒಂದು ಪಾಯಿಂಟಿಗೆ. ಬೇಗ ಬೇಗ ಮಾಡಿಬಿಟ್ರೆ ಆಗಬಹುದು, ಬಟ್ ನಂದೇನು ಹೀಗೆ ನಿಧಾನವಾಗಿ ಆಗ್ತದೆ. ಆಯಿತು, ಅವಶಿಷ್ಟಂ ಆಗಾಮಿ ಪಾಠೆ ಕುರ್ಮಃ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ.